श्रीमद्भागवत महापुराणं प्रथमस्कन्धः अथ षोडशोऽध्यायः 16வது अध्यायं परीक्षितिन् दिग्विजयं। सूत उवाच ततः परीक्षिद्विजवर्य शिक्षया महाभागवतस्य शासः यथा हि सूत्याम् अभिजातकोविदाः समादिशन् विप्रमहद्गुणस्तथा स उत्तरस्य तनयाम् उपयेम इरावतीं जनमे जयातीं चतुरस्तस्याम् उत्पादयत्सुतान् आजहाराश्वमेधां स्त्रीं गङ्गायां भूरि दक्षिणां शारद्वतं गुरुं कृत्वा देवायत्राक्षिगोचराः निजग्राहौजसा वीरः कलिं दिग्विजये क्वचित् नृपलिङ्गधरं शूद्रं घ्नन्तं गोमिथुनं पता। शौनक उवाच कस्य हेतोर्निजग्राह कलिं दिग्विजये नृपः हृदेव चिह्नदृक्शूद्रः कौसौघां यः पदाहनत् तत्कथ्यतां महाभाग यदि कृष्णकथाश्रयम् अथवास्य पदाम्भोजमकरन्दलिहां सतां किमन्यैरसदालापैरायुषो यदसत्व्ययः क्षुद्रायुषां नृणाम् अङ्गमत्यानामृतमिच्छताम् इहो बहूतो भगवान् मृत्युशामित्रकर्मणि न कश्चिन्म्रियते तावत् यावदास्तैहान्तकः एतदर्थं हि भगवान् आहूतः परमर्षिभिः अहो नृलोके पीयेत हरिलीलामृतं वचः मन्तस्य मन्तप्रज्ञस्य वयो मन्दायुषश्च वै निद्रया ह्रियते नक्तं दिवा च व्यर्थकर्मभिः। सूत उवाच यदा परीक्षित् कुरुजाङ्गले शृणोत् कलिं प्रविष्टं निजचक्रवर्तिते निशम्य वार्ताम् अनतिप्रियां ततः शरासनं संयुगशौण्डिराददे स्वलङ्कृतं श्यामतुरङ्गयोजितं रथं मृगेन्द्रध्वजमाश्रितः पुरात् ऋतो रथाश्वद्विपपत्तियुक्तया स्वसेनया दिग्विजयाय निर्गतः भद्राश्वं केतुमालं च भारतं चोत्तरान् कुरून् किं पुरुषादीनि वर्षाणि विजित्य जगृहे बलिं तत्र तत्रोपशृण्वान् स्वपूर्वेषां महात्मनां प्रगीयमानं च यश कृष्णमाहात्म्यसूचकम् आत्मानं च परित्रातम् अश्वत्थाम्नोऽस्त्रतेजसः स्नेहं च वृष्णिपार्थानां तेषां भक्तिं च केशवे तेभ्यः परमसन्तुष्टः प्रीत्युज्जृम्भितलोचनः नः धनानि वासांसि ददौ हारान् महामनाः सारथ्यपार्षदसेवनसख्यदौत्य वीरासनानुगमनस्तवनप्रणामान् स्निग्धेषु पाण्डुषु जगत्प्रणतिं च विष्णोर्भक्तिं करोति नृपतिश्चरणारविन्दे तस्यैवं वर्तमानस्य पूर्वेषां वृत्तिमन्वहम् नातिदूरे किलाश्चर्यं यदासीत् तन्निबोध मे धर्मः पतैकेन चरन् विच्छायाम् उपलभ्य गां पृच्छति समाश्रुवदनां विवत्साम् इव मातरं धर्म उवाच कच्चित् भद्रेणामयमात्मनस्ते विच्छायासिं लायते षण्मुखेन
आलक्ष्ये भवतीमन्तराधिं धूरे बन्धुं शोचसि कञ्चनाम्ब पादैर्न्यूनं शोचसि मैकपादम् आत्मानं वा वृषलैर्भोक्ष्यमानम् आहोसुरादीन् हृदयज्ञभागान् प्रजावुतस्मिन्मघवत्यवर्षति अरक्ष्यमाना स्त्रियवुर्विबालान् शोचस्यथो पुरुषादैरिवार्तान् वाचं देवीं ब्रह्मकुले कुकर्मणि अब्रह्मण्ये राजकुले कुलग्र्यान् किं क्षत्रबन्धून् कलिनोपसृष्टान् राष्ट्राणि वा तैरवरोपितानि इतस्ततो वाशनपानवासः स्नानव्यवायोन्मुखजीवलोकं यद्वाम्भते भूरिभरावतार कृतावतारस्य हरे धरित्री अन्तर्हितस्य स्मरते विसृष्टा कर्माणि निर्वाणविलम्बितानि इदं ममाचक्ष्वतवादिमूलं वसुन्धरे येन विकर्षितासि कालेन वा ते बलिनां बलीयसा सुरार्चितं हिं कृतमम्ब सौभगम् धरण्युवाच भवान् हि वेद तत्सर्वं यन्मां धर्मानुपृच्छसि चतुर्भैर्वर्तसे येन पादैर्लोकसुखावहैः सत्यं शौचं दया क्षान्तिस्त्यागसन्तोष आर्जवं शमोदमस्तपः साम्यं तितिक्षोपरतिश्रुतं ज्ञानं विरक्ति ऐश्वर्यं शौर्यं तेजोबलं स्मृतिः स्वातन्त्र्यं कौशलं कान्तिर्धैर्यं माधवमेव च प्रागल्भ्यं प्रश्रयशीलं सह ओजोबलं भकः गाम्भीर्यं स्थैर्यमास्तिक्यं कीर्तिर्मानोऽनहङ्कृतिः एते चान्ये च भगवन्नित्या यत्र महागुणाः प्रार्थ्यामहत्वमिच्छद्भिर्नव्यन्ति स्म कर्हि चेत् तेनाहं गुणपात्रेण श्रीनिवासेन साम्प्रतं शोचामि रहितं लोकं पाप्मना कलिनेक्षितम् आत्मानं चानुशोचामि भवन्तं चामरोत्तमं देवान् पितॄन् ऋषीन् साधून् सर्वान् वर्णांस्तथाश्रमान् ब्रह्मादयो बहुतितं यदभाङ्गमोक्ष कामास्तपः समचरन् भगवत्प्रपन्नाः सा श्रीस्ववासमरविन्दवनं विहाय यत्पादसौभगमलं भजतेऽनुरक्ता तस्याहमब्जकुलिशाङ्कुशकेतुकेतैः श्रीमत्पदैर्भगवतः समलङ्कृताङ्गी त्रीणत्यरोच उपलभ्य ततो विभूतिं लोकान् समां व्यसृजत् उत्स्यमयतीं तदन्ते यो वै ममातिभरमासुरवंशराज्ञाम् अक्षौहिणी शतमपानुतदात्मतन्त्रः त्वां दुस्तमूनपदमात्मनि पौरुषेण सम्पादयन् यदुषुरं यमभिप्रदङ्गम् का वा सहेतविरहं पुरुषोत्तमस्य प्रेमावलोकरुचिरस्मितवल्गुजल्पैः स्थैर्यं समानमहरन्मधुमानिनीनां होमोत्सवो मम यदङ्घ्रिविटङ्कितायाः तयोरेवं कथयतो पृथिवी धर्मयोस्तदा परीक्षिन्नाम राजर्षिः प्राप्तः प्राचीं सरस्वती इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथमस्कन्धे पृथिवीधर्मसंवादो नाम षोडशोऽध्यायः। हरे नमः।